भद्रं कर्णेभिः शृणुजाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुपागुंसस्तनूभिः यशेम देवहितं यदाजुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिश्शान्तिश्शान्तिः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धत्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वञ्चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लजमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा आत्पदानि त्वं गुणत्रजातीतः त्वं अवस्थात्रजातीतः त्वं देहत्रजातीतः त्वं कालत्रजातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रजात्मकः त्वां योगिनोऽध्याजन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोऽं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगंहिता सन्धिः सैषा गणेश विद्या गणक ऋषिः निजृद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतं
आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थूलम्बोदराजैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदथर्वशीर्षंयोधीते स ब्रह्मभूजाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीजानोति वसकृतं पापं नाशयति प्रातरधीजानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो पापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देयम् यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यञ्यं काममधीते तन्तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नन् जपति स विद्यावान् भवति इत्यथर्वणवाक्यम् ब्रह्माद्यावरणम् विद्यान्न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वै श्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति समेधावान् भवति यो मोदकसहस्रेण गजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्गजति स सर्वल्लभते स सर्वल्लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवाजात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद भद्रं गृण्डेभिः शृणुजामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागंसस्तनूभिः यशेमदेवहितं यदाजुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ अहं रुद्रेभिर्वसुभिश्चराम्यहमा आदित्यैरुत विश्वदेवैः अहं मित्रावरुणो भाभिभर्म्यहमिन्द्राग्नी अहमश्विनो भा अहं सोममाहनसं बिभर्म्यहं त्वष्टा आरभुतपूषणं भगम् अहं दधामि द्रविडं हविष्मते सुप्राव्ये ए गजमानाय सुन्वते अहं राष्ट्री सङ्गमनीवसूनां चिकितुषी प्रथमा जज्ञिजानाम् तां मा आदेवाव्यदधुः पुरुत्रा भूरिस्थात्रां भूर्या आवेशयन्तीम् मजासो अन्नमत्तिजो विपश्यति गः प्राणिति गईं शृणोत्युक्तम्
अमन्तवो मान्त उपक्षिगन्ति श्रुधिश्रुतश्रद्धिवन्ते वदामि अहमेव स्वजमिदं वदामि जुष्टं देवेभिरुतमारुषेभिः यं कामजेतन्तमुग्रं कृणोमि तं ब्रह्माणन्तमृषिं तं सुमेधाम् अहं रुद्राजधनुरातनोमि ब्रह्मद्विशेषरवेहन्तव अहं जना आगसमदं कृणोम्यहं द्यावा पृथिवी आविवेश अहं सुवे पितरमस्य मूर्धन्ममजो निरप्स्वा अन्तः समुद्रे ततो वितिष्ठे भुवनानु विश्वोतामून्द्याम् वर्ष्मणोपस्पृशामि अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यै तावती महिना सम्बभूव ॐ शान्तिश्शान्तिश्शान्तिः ॐ रात्रिव्यख्यदा जते पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियो ओधिता ओर्वप्रा अमर्त्या निवतो देव्यो उद्वताः ज्योतिषा बाधते तमाः निरुस्वसा आरमस्कृतोषसन् देव्या जति अपेदुहासते तमाः सानो अद्ययस्या वजन्नितेजामन्न विक्ष्महि वृक्षेण वसतिं वजाः निग्रामा आसो अविक्षत निपद्वन्तो निपक्षिणाः निश्येना सश्चिदर्थिनाः यावजा वृक्या अमृकं यवजस्तेन मूर्म्ये अथा नः सुतरा अभव उपमापेऽपि सप्तमः कृष्णं व्यक्तमस्थिता उषर्णेव जातजा उपतेगा इवाकरं वृणीष्व दुहितर्दिवः रात्रिस्तो मन्न जिज्ञुषे ॐ शान्तिश्शान्तिश्शान्तिः ॐ बलित्था तद्वपुषे धाजि दर्शतं देवस्य भर्गः सहसोजतो जनी यदीमुपह्वरते साधते मतिर्हृतस्य धेना अनयन्तसश्रुताः पृक्षो वपुः पितुमान्नित्य आचजेद्वितीयमा सप्तशिवासु मातृषु तृतीयमस्य वृषभस्य दोहसे दश प्रमतिम् जनयन्त जोषणः निर्यतीम् बुधान्महिषस्य वर्पस ईशानासश्यवसाक्रन्तसूरजाः यदि मनुप्रतिभो मध्व आधवे गुहासन्तम् मातरिष्वा अमथायति प्रयत्पितुः परमान्नीयते पर्यापृक्षुधो अभिरुधोदम् सुरोहति उभायदस्य जनुषंयदिन्वत आदिद्यविष्ठो अभवद्घृणा शुचिः आदिन्मातृराविशद्या स्वाशुचिरहिंस्यमान उर्विजा विवा आवृधे अनुजत्पूर्वा अरुहत्सनाजुवो निनव्यसीष्वरासुधावते ॐ शान्तिश्शान्तिश्शान्तिः ॐ
जातवेदसे सुनवामसो मम राति यतो निदहति वेदः स नः परिषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णान्तपसा ज्वलन्तीं वैरोचनीं कर्म फलेषु जुष्टा दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारजानं व्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवतो कार्यतनजाय चय्योः विश्वानि नो दुर्गः जातवेदः सिन्धुन्दनावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यपिता तनूनाम् पृतनाजितकं सहमानमुग्रमग्निकं हुवेम परमात्सधस्थात् स नः परिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्रोषिकमीड्यो अध्वरेषु सनाच्च होतानं यश्च सत्सि स्वाञ्चाग्रे तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवील्लोक इह मादयन्ताम् कात्याजनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ शान्तिः शान्तिः शान्तिः। ॐ त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं शर्धो मारुतं वृक्ष ईशिषे त्वं वातैररुणैर्यासि शङ्गजः त्वं भूषा विधतः पासि नुत्पना देवादेवेषु श्रयध्वम् प्रथमाद्वितीयेषु श्रयध्वम् द्वितीयास्तृतीयेषु श्रयध्वम् तृतीयाश्चतुर्थेषु श्रयध्वम् चतुर्थाः पञ्चमेषु श्रयध्वम् पञ्चमाष्ठेषु श्रयध्वम् षष्ठाः सप्तमेषु श्रयध्वम् सप्तमा अष्टमेषु श्रयध्वम् अष्टमा नवमेषु श्रयध्वम् नवमा दशमेषु श्रयध्वम् दशमा एकादशेषु श्रयध्वम् एकादशा द्वादशेषु श्रयध्वम् द्वादशास्त्रयोदशेषु श्रयध्वम् त्रयोदशाश्चतुर्दशेषु श्रयध्वम् चतुर्दशाः पञ्चदशेषु श्रयध्वम् पञ्चदशाः षोडशेषु श्रयध्वम् षोडशाः सप्तदशेषु श्रयध्वम् सप्तदशा अष्टादशेषु श्रयध्वम् अष्टादशा एकान्नविगुंशेषु श्रयध्वम् एकान्नविगुंशा विगुंशेषु श्रयध्वम् विगुंशा एकविगुंशेषु श्रयध्वम् एकविगुंशा द्वाविगुंशेषु श्रयध्वम् द्वाविगुंशास्त्रयो विगुंशेषु श्रयध्वम् त्रयो विगुंशाश्चतुर्विगुंशेषु श्रयध्वम् चतुर्विगुंशाः पञ्चविगुंशेषु श्रयध्वम् पञ्चविगुंशाः षड्विगुंशेषु श्रयध्वम् षड्विगुंशाः सप्तविगुंशेषु श्रयध्वम्
सप्त विगुंश अष्ट विगुंशेषुस्रजध्वम् अष्ट विगुंश एकान्न त्रिगुंशेषुस्रजध्वम् एकान्न त्रिगुंशास्त्रिगुंशेषुस्रजध्वम् त्रिगुंश एकत्रिगुंशेषुस्रजध्वम् एकत्रिगुंशाद्वात्रिगुंशेषुस्रजध्वम् द्वात्रिगुंशास्त्रगस्त्रिगुंशेषुस्रजध्वम् देवास्त्रिरेकादशास्त्रिस्त्रयस्त्रिगुंशाः उत्तरे भवत उत्तरवर्त्मान उत्तरसत्त्वानः यत्काम इदं जुहोमि तन्मे समृद्ध्यताम् वजग्रस्यामपतजोरजीणाम् भूर्भुवस्व स्वाहा ॐ शान्तिश्शान्तिश्शान्तिः। ॐ भद्रं कर्णेभिः शृणुजामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुपागंसस्तनूभिः व्यशेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिश्शान्तिश्शान्तिः। ॐ नमो ब्रह्मणे नमो अस्त्वग्नजे नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ॐ शान्तिश्शान्तिश्शान्तिः। ॐ नमो वाचे याचोदिता याचानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नम ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यो मामामृषजो मन्त्रकृतो मन्त्रपतयः परा दुर्वाहमृषीन्मन्त्रकृतो मन्त्रपतीन् परादां वैश्वदेवीं वाचमुद्यासकं शिवामतस्ताञ्जुष्टां देवेभ्यः शर्म मेद्यौ शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तृण उपस्तरणं मे प्रजायै पशूनां भूजादुपस्त तरणमहं प्रजायै पशूनां भुजा सम्प्राणापानौ मृत्योर्मापातं प्राणापानौ मामाहासिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभाजै पितरो नुमदन्तु। ॐ शान्तिश्शान्तिश्शान्तिः। ॐ शन्नो वातः पवतां मातरिश्वा शन्नस्तपतु सूर्यः अहानिशं भवन्तु नश्शगं रात्रिः प्रतिधीयताम् शमुषा नो व्युच्छतु शमादित्य उदेतु नः शिवा नश्यन्तमा भव सुमृडीका सरस्वती मा ते व्योमसन्दृशी।
इडा जैवास्त्वसिवास्तु मद्वास्तु मन्तो भूजास्ममावास्तो अश्चित्स्मह्यवास्तु स भूजाद्यो अस्मान् वेष्टियञ्च भजन् विष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूजास्ममा प्रतिष्ठायाश्चित्स्मह्य प्रतिष्ठः स भूजाद्योऽस्मान् वेष्टियञ्च भजन् विष्मः आवातवाहि भेषजं विवातवाहि यद्रपः त्वगं हि विश्वभेषजो देवानां दूत ईयसे द्वाविमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रपः यददो वातते गृहे मृतस्य निधिर्हितः ततो नो देहि जीवसे ततो नो धेहि भेषजम् ततो नो मह आवहवात आवातु भेषजम् शम्भूर्मजो भूर्नो हृदे प्रण आयोगंषितारिषत् इन्द्रस्य गृहोऽसि तन्त्वा प्रपद्ये स गुःसाश्वः सहजन्मे अस्थितेन भूः प्रपद्ये भुवः प्रपद्ये सुभः प्रपद्ये भूर्भुवः सुभः प्रपद्ये वाजुम् प्रपद्येनार्तान् देवताम् प्रपद्येष्मानमाखण्डम् प्रपद्ये प्रजापतेर्ब्रह्मकोशम् ब्रह्म प्रपद्य ओम् प्रपद्ये अन्तरिक्षम् व उर्वन्तरम् बृहदग्नजः पर्वताश्च जजावात स्वस्त्यास्वस्तिमान्तजा स्वस्त्यास्वस्तिमानसानि प्राणापानौ मृत्योर्मापातम् प्राणापानौ मामाहासिष्ठम् मयि मेधाम् मयि प्रजाम् मयि अग्निस्तेजो दधातु मयि मेधाम् मयि प्रजाम् मयीन्द्र इन्द्रियम् दधातु मयि मेधाम् मयि प्रजाम् मयि सूर्योऽभ्राजो दधातु द्युभिरक्तुभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः कजानश्चित्र आभुवदूती सदा वृधः सखा कजाशचिष्ठजावृता कस्त्वा सत्यो मदानाम् मगम् हिष्ठो मत्सदन्धसः दृढा चिदारुजेवसु अभीषुणः सखीनामभिता चरितॄणाम् शतम् भवास्यूतिभिः वयः सुपर्णा उपसेतुरिन्द्रम् प्रियमेधा ऋषजो नाधमानाः अपध्वान्तमोर्नुहि पूर्ध्य चक्षुर्मुग्ध्यस्मान्निधदेव बद्धान् शन्नो देवीरभिष्टज आपो भवन्तु पीतजे शञ्योरभिस्रवन्तु नः ईशानावार्याणाम् क्षयन्तीश्चर्षणीनाम् अपोयाचामि भेषजम् सुमित्रा न आप ओषधयः सन्तु दुर्मित्रास्तस्मै भूजा सुर्यो अस्मान् वेष्टियञ्च वयन् विष्मः आपो हिष्ठामजो भुवस्तान ऊर्जे दधातन महेरणागचक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतेरिव मातरः तस्मा अरङ्गमामभोजस्य क्षजा यजिन्वथा आपो जनजथा च नः
पृथिवी शान्ता साग्निदा शान्ता सामे शान्ता शुचकं शमयतु अन्तरिक्षकं शान्तं तद्वाजुना शान्तं तन्मे शान्तकं शुचकं शमयतु द्यौः शान्ता सादित्येन शान्ता सामे शान्ता शुचकं शमयतु पृथिवी शान्तिरन्तरिक्षकं शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तरदिशाः शान्तिरग्निः शान्तिर्वाजुः शान्तिरादित्यः शान्तिश्चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधजः शान्तिर्वनस्पतजः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिश्चान्तिर्मे अस्तु शान्तिः तजाहकं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः येह श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्त मनोत्तिष्ठन्तु मामागश्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहासिषुः उदायुषा स्वायुषो दोषधीनागं रसेनोत्पर्जन्यस्य शुष्मेणोदस्थाममृतागम् अनु तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतकं शृणवाम शरदः शतं ब्रब्रवाम शरदः शतमजीतास्याम शरदः शतं ज्योक्ष सूर्यं दृशे य उदगान्महतोर्णवा द्विभ्राजमानः शरीरस्य मध्यात्समा वृषभो लोहिताक्षः सूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोतन्यसि ब्रह्मण आनीस्थो ब्रह्मण आवपनमसि धारितेजं पृथिवी ब्रह्मण महीधारितमेनेन महदन्तरिक्षं दिवन्दाधार पृथिवीगं स देवाय्यदहं वेद तदहं धारजानि मामद्वेदोऽधिविस्रसत् मेधामनीषे मा विशतागं समीचे भूतस्य भव्यस्यावरुध्यै सर्वमाजुरजाणि सर्वमाजुरजाणि आभिर्गेर्भिर्यततो न ऊनमाप्याजय हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रारुजासि भूरिष्ठभाजो अधते स्याम ब्रह्म प्रावादिष्मतन्नो माहासीत् ॐ शान्तिः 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 ॐ सन्त्वाशिञ्चामि यजुषा प्रजामाजुर्धनं च ॐ शान्तिः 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 ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 ॐ
शन्नो मित्रस्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावीत् आवीन्माम् आवीद्वक्तारम् ॐ शान्तिश्शान्तिश्शान्तिः ॐ तच्छञ्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिश्शान्तिश्शान्तिः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिश्शान्तिश्शान्तिः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिश्शान्तिश्शान्तिः निकामे निकामे नो नो निकामे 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 नः पर्जन्यः पर्जन्यो नो निकामे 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 नः पर्जन्यः निकामे निकाम इति निकामे निकामे नः पर्जन्यः पर्जन्यो नो नः पर्जन्यो वर्षतु वर्षतु पर्जन्यो नो नः पर्जन्यो वर्षतु पर्जन्यो वर्षतु वर्षतु पर्जन्यः पर्जन्यो वर्षतु फलिन्यः फलिन्यो वर्षतु पर्जन्यः पर्जन्यो वर्षतु फलिन्यः वर्षतु फलिन्यः फलिन्यो वर्षतु वर्षतु फलिन्यो नो नः फलिन्यो वर्षतु वर्षतु फलिन्यो नः फलिन्यो नो नः फलिन्यः फलिन्यो न ओषधज ओषधयो नः फलिन्यः फलिन्यो न ओषधजः न ओषधज ओषधजो नो न ओषधजः पच्यन्ताम् पच्यन्तामोषधजो नो न ओषधजः पच्यन्ताम् ओषधजः पच्यन्ताम् पच्यन्तामोषधज ओषधजः पच्यन्ताम् योगक्षेमो योगक्षेमः पच्यन्तामोषधज ओषधजः पच्यन्ताम् योगक्षेमः पच्यन्ताम् योगक्षेमो योगक्षेमः पच्यन्ताम् पच्यन्ताम् योगक्षेमो नो नो योगक्षेमः पच्यन्ताम् पच्यन्ताम् योगक्षेमो नः योगक्षेमो नो नो योगक्षेमो योगक्षेमो नः कल्पताम् कल्पताम् नो योगक्षेमो योगक्षेमो नः कल्पताम् योगक्षेम इति योग क्षेमः नः कल्पताम् कल्पताम् नो नः कल्पताम् कल्पतामिति कल्पताम् निकामे निकामे नः पर्जन्यो वर्षत्वित्याह निकामे निकामे ह वै तत्र पर्जन्यो वर्षति यत्रैतेन जज्ञे न जजन्ते फलिन्यो न ओषधजः पच्यन्तामित्याह फलिन्यो ह वै तत्रौषधजः पच्यन्ते यत्रैतेन जज्ञे न जजन्ते
योगक्षेमो नः कल्पतामित्याह कल्पते ह वै तत्र प्रजाभ्यो योगक्षेमः यत्रैतेन यज्ञेन यजन्ते ॐ शान्तिश्शान्तिश्शान्तिः हरिः ॐ दत्सत् श्रीरामकृष्णार्पणमस्तु।